ओं नमोस्तु रामाय लक्ष्मणाय दिव्यै च तस्यै जनकात्मजायै नमोस्तु रुद्रेन्द्र यमानिलेभ्यो नमोस्तु चन्द्रार्कमरुद्गणेभ्यः। ओं श्री सीतारामचन्द्राभ्यां नमाय। अथ एकोनचत्वारिंशः सर्गः। मणिं दत्त्वा ततः सीता हनुमन्तमथाब्रवीत् अभिज्ञानमभिज्ञातमेतद् रामस्य तत्त्वतः। मणिं दृष्ट्वा तु रामो वै त्रयाणां संस्मरिष्यति वीरो जनन्या मम च राज्ञो दशरथस्य च स भूयस्त्वं समुत्साह चोदितो हरिषत्तम। अस्मिन् काल समुत्साहे प्रचिन्त्य यदुत्तरं तमस्मिन् काल निर्योगे प्रमाणं हरिषत्तम। तस्य चिन्त्य जो जत्नो दुःखक्षय करो भवेत् हनुमन् यत्नमास्थाय दुःखक्षय करो भव। स तथेति प्रतिज्ञायां आरतिर्भीं विक्रम शीर्षा वन्द्य वैदेहीं गमनायोपचक्रमे। ज्ञात्वा सम्प्रस्थितं देवी वानरं पवनात्मजं बाष्पगद्गदया वाचा मैथिली वाक्यमब्रवीत्। हनुमन् कुशलं ब्रूया सहितो राम लक्ष्मणो सुग्रीवं च साहामात्यं सर्वान् वृद्धान् स वानरान्। ब्रूयास्त्वं वानरश्रेष्ठ कुशलं धर्मसंहितं यथा च स महाबाहुर्मां तारयति राघव अस्मात् दुःखाम्बुसं संरोधात् त्वं समाधातुमर्हसि जीवन्तीं मां यथा राम संभावयति कीर्तिमान्। तत्त्वया हनुमन् वाच्यं वाचा धर्मवाप्नुहि। नित्यमुत्साहयुक्तस्य वाचा श्रुत्वा मयेरिता वर्धिष्यते दासरथे पौरुषं मदवाप्तये मत्सन्देशयुता वाचस्त्वत्तः श्रुत्वैव राघव पराक्रमे मतिं वीरो विधिवत् संविधास्यति। सीतायास्तद्वचः श्रुत्वा हनुमान् मारुतात्मजः शिरस्यञ्जलिमाधाय वाक्यमुत्तरमब्रवीत्। क्षिप्रमेष्यति काकुत्सो हरिरीक्षप्रवरैर्वृतः यस्ते युधि विजित्यारिन् शोकं व्यपनयिष्यति। नहि पश्यामि मर्त्येषु न सुरेषु सुरेषु वा जस्तस्य वंतो बाणान् स्थातमुत्साह ते ग्रतः अप्यर्कमपि पर्जन्यमपि वैवस्वतं यमम्। स हि शोढुम्रणे शक्तस्तव हेतुर्विशेषतः स हि सागरपर्यन्तां महिं साधितुमर्हति। तन्निमित्तो हि रामस्य जयो जनकनन्दनी। तस्य तद्वचनं श्रुत्वा सम्यक् सत्यं सुभाषितं जानकी बहुमेनेतं वचनं चेदमब्रवीत्। ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः भर्तृष्णेहान्वितं वाक्यं सौहार्दादनुमानयत। यदि वा मन्यसे वीर वसिकाः मरिन्दमा कस्मिंश्चित् संवृते देशे विश्रान्तः सो गमिष्यसि। मम चैवाल्पभाग्याया सान्निध्यात् तव वानर अस्य शोकस्य महतो मुहूर्तं मोक्षणं भवेत्। ततो हि हरिशार्दूल पुनरागमनाय तु प्राणानामपि सन्देहो मम स्यान्नात्र संशयः। तवा दर्शनजा शोको भूयो मां परितापयेत् दुःखादुःपरामृष्टां दीपयन्निव वानर। अयं च वीरसन्देहस्तिष्ठति ममाग्रतसु महास्वत्सहायेषु हरिऋक्षेषु हरीश्वर कथं नु खलु दुष्पारं तरिष्यन्ति महोदधिं तानि हरिऋक्षसैन्यानि तव वानरवरात्मजो। त्रयाणामेव भूतानां सागरस्येह लङ्घने शक्ति स्याद्वैन्तेयस्य तव वा मारुतस्य वा तदस्मिन् कार्ये निर्योगे वीरेवं दुरतिक्रमे किं पश्यसे समाधानं त्वं हि कार्यविदाम्बर। काममस्य त्वमेवेकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्नः यशस्यस्ते फलोदय। बले समग्रैर्युधि मां रावणं जित्य संयुगे विजयी स्वपुरं यायात् तस्य सदृशं भवेत्। बलेस्तु संकुलां कृत्वा लङ्कां परबलार्दनः मां नये यदि काकुत्स्थस्तस्य सदृशं भवेत्। तद्यथा तस्य विक्रान्तं मनुरूपं महात्मना भवेदाहसूरस्य तथा तमुपपादय। तदर्थोपहितं वाक्यं तत्सृतं हेतुसंहितं निशम्य हनुमान् शेषं वाक्यमुत्तरमब्रवीत्। देवी हरिसैन्यानाम् ईश्वरः प्लवताम्बरः सुग्रीवः सत्यसम्पन्नस्तवार्थे कृतनिश्चयः स वानरसहस्राणां कोटिभिरभिसंवृतः। क्षिप्रमेष्यति वैदेही राक्षसानां निवर्हणः। तस्य विक्रमसम्पन्ना सत्त्ववन्तो महाबला मनः सङ्कल्पसम्पाता निदेशे हरिस्थिता। येषां न परिणाधस्तान् न तिर्यक् सज्जते गति न च कर्मसु सीदन्ति महत्स्वमित तेजसः। अस्कृतैर्महोत्साहे स सागरधराधरा प्रदक्षिणी कृता भूमिर्वायुमार्गानुसारेभिः मद्विशिष्टा च तुल्या स सन्ति तत्र वनोत्सव मत्तः प्रत्यवरा कश्चिन्नास्ति सुग्रीवसन्निधो अहं तावद्यः प्राप्तः किं पुनस्ते महाबलाः। नहि प्रकृष्टा प्रेष्यन्ते इतरे जना तदलं परितापेन देवी शोको व्यपयितु ते एकोत्पातेन ते लङ्कां मेष्यन्ति हरियोत्पा मम पृष्ठगतौ तौ च जन्दसूर्जा विवोदितो तत्सकाशं महासंघो नृसिंहावागमिष्यत। तौ हि वीरो नरवरो सहितो राम लक्ष्मणो आगम्य नगरीं लङ्कां सायिकेर्विधमिष्यतः। सगनं रावणं हत्वा राघवो रघुनन्दन त्वमादाय वरारोहे स्वपुरीं प्रति यास्यति। तदा स्वसिहि भद्रं ते भवत्वं कालकाङ्क्षिणी न चिराद् रक्षसे रामं प्रज्वलन्तमिवानलं। निहते राक्षसेन्द्रे च सपुत्रामात्यबान्धवे त्वं समेष्यसि रामेण शशाङ्के नेव रोहिणी। क्षिप्रं
त्वं देवी शोकस्य पारं द्रक्ष्यसि मैथिली रावणं चैव रामेण द्रक्ष्यसे नीतं बलात् एवम् आश्वास्य वैदेहीं हनुमान् मारुतात्मज गमनाय मतिं कृत्वा वैदेहीं पुनरब्रवीत् तमरिघ्नं कृतात्मानं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपागतं नक्दंष्ट्रायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वानरेन्द्रावान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शैलं बुधनिकाशानां लङ्कामलयशानुषून् नदतां कविमुख्यानां मार्जयूथान्यनेक्ष स तु मर्मणिघोडेन ताडितो मन्मथे सुना न शर्मलभते राम सिंहार्देति वद्विपः रुद्मादेवी शोकेन मा भूत्ते मनसो वयं सचिव भर्त्रा सक्रेण सङ्गमेष्यसि शोभने रामाद्विशिष्टा कोऽन्योऽस्ति कश्चित् सौमित्रिणा समः अग्निमारुत्कल्पोतो भ्रात्रो तव संश्रयो नास्मिंश्चिरं वत्स्यसि देवि देशे रक्षो गणैरद्युजते रौद्रेण ते चिरादागमनं प्रियस्य क्षमस्वसङ्गं कालमात्रम् इत्यार्थे श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे 39 सर्गं श्री सीतारामचंद्रार्पणमस्तु। चत्वारिंशः सर्गः श्रुत्वा तु वचनं तस्य वायुसूनुर्महात्मना उवाचात्महितं वाक्यं सीता सुरसुतोपमा त्वां दृष्ट्वा प्रियवक्तारं सम्प्रहिष्यामि वानरः सञ्जातस्यैव वृष्टिं प्राप्य वसुन्धरा यथा तं पुरुषव्याघ्रं गात्रे शोकाविकर्षिते संस्पृशेयं सकामाहं तथा कुरु दयां मयि अभिज्ञानं च रामस्य दद्या हरिगणोत्तमा शिक्षामि शीतं काकस्य कोपादेकाक्षिशातनिं मनः शिलायास्तिल्को गण्डपार्श्वे निवेशिता त्वया प्रणस्ते तिलके तं किल स्मर्तुमर्हसि स वीर्यवान् कथं सीतां हृतां समनुमन्यसे वसन्तीं रक्षसां मध्ये महेन्द्रवरुणोपमा एष चूडामणिर्दिव्यो मया सुपरिरक्षितः एतं दृष्ट्वा प्रहृष्यामि व्यसने त्वामिवानघ एष निर्यातितः श्रीमान् मया ते बारिशं भव अतः परं न शक्ष्यामि जीवितुं शोकलालसा असह्यानि च दुःखानि वाचस्स हृदयच्छिदा राक्षसे स सम्भाषं तत्कृते मर्शयाम्यहं धारयिष्यामि माशं तु जीवितं शत्रुसूदना मासादुर्ध्वं न जीविष्ये त्वया हीना नृपात्मज घोरो राक्षसराजोऽयं दृष्टिश्च न सुखामयी त्वां च श्रुत्वा विसर्जन्तं न जीवेयमपि क्षणं वैदेह्यावतनं श्रुत्वा करुणं साश्रुभाषितम् अथा ब्रवीन् महातेजा हनुमान् मारुतात्मजा तच्छोकविमुखो रामो देवी सत्येन ते सपे रामे शोकाभिभूते तु लक्ष्मणः परितप्यते दृष्टा कथञ्चित् भवति न कालः परिदेवितुम् इमं मुहूर्तं दुःखानाम् अन्तं द्रक्ष्यसि भामनि तावुभो पुरुषव्याघ्रो राजपुत्रा वनिन्दितो त्वद्दर्शन कृतोत्साहो लङ्कां भस्मीकरिष्यतः हत्वा तु समरे रक्षो रावणं सह बान्धवे राघवो त्वां विशालाक्षि स्वां पुरीं प्रति नेष्यतः यत्तु रामो विजानीयादभिज्ञानमनिन्दिते प्रीतिसञ्जननं भूयस्तस्य त्वं दातुमर्हसि सा ब्रवीद् दत्तमेवाहो मया विज्ञानमुत्तमम् एतदेव हि रामस्य दृष्ट्वा यत्नेन भूषणं श्रद्धेयं हनुमन्वाक्यं तव वीर भविष्यति स तं मणिवरं गृह्य श्रीमान् पलवगसत्तमः प्रणम्य शिरसा देवीं गमनायोपचक्रमे तमुत्पात्कृतोत्साहमवेक्ष्य हरियुत्पं वर्धमानं महावेगम् उवाच जनकात्मजा अश्रुपूर्णमुखी दीना बाष्पगद्गदया गिरा हनुमन् सिंह संका भ्रातरो राम लक्ष्मणो सुग्रीवं च साहमात्यं सर्वान् ब्रूयाणामयं यथा च स महाबाहुर्मां तारयति राघव अस्मात् दुःखामुसंरोधात् त्वं समाधातुमर्हसि इदं च तीव्रं शोकवेगं रक्षोभिरेवि परिवर्षनं च ब्रूयास्तु रामस्य गतः समीपं शिवस्य तेद्भास्तु हरिप्रवीरः स राजपुत्र्या प्रतिवेदितार्थः कपिकृतार्थः परिहृष्टचेता तदल्पशेषं तत्समीक्ष्य कार्यं दिशं हृदीचिं मनसा जगाम। इत्यार्थ श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे 40 सर्ग ओम श्री सीतारामचंद्रार्पणमस्तु। अथ 41 सर्ग स च वाग्विप्रशस्ताभिर्गमिष्यन् पूजितस्तया तस्मादेशादपाक्रम्य चिन्तयामास वानरः अल्पशेषमिदं कार्यं दृष्टेयमसि ते क्षणा तेनुपायानतिक्रम्य चतुर्दैः दृश्यते न सामरक्षसु पुनाय कल्पते न दानमर्थोपचितेषु युज्यते न वेदसाध्या बलदर्पिता जनाः पराक्रमस्त्वेषममेह रोचते न चास्य कार्यस्य पराक्रमादृते विनिश्चयः कश्चिदिहोपपद्यते हतप्रवीराश्चरणे तु राक्षसा कथञ्चिदीयुर्जति हाद्यमार्दवं कार्यकर्मणि निर्वृत्ते जो बहुन्यपि साधयेत् पूर्वकार्याविरोधेन सा कार्यं कर्तुमर्हति स्वकार्यं कर्तुमर्हति न एकसाधको हेतु स्वल्पस्यापि कर्मणा जो ह्यर्थं बहुधा वेद स समर्थोर्थ साधने यैव तावत् कृतनिश्चयो हेयं व्रजेयमद्य प्लवगेश्वरालयं परात्मसम्मर्द विशेषतत्त्ववित् ततः कृतं स्यान्मम भर्तृशासनं कथं नु खल्वद्य भवेत् सुखागतं प्रसह्य युद्धं मम राक्षसैषः तथैव खल्वात्मबलं च सारवत् समानयेन मां च रणे दशानना तथा समासाद्य रणे दशाननं समन्त्रिवर्गं सबलं सयायिनं हृदि स्थितं तस्य मतं बलं च सुखेन मत्वाहमितः पुनर्व्रजे इदमस्य निशंस्यं नन्दोवो इदमस्य निशंसस्य नन्दनोपममुत्तमं वनं नेत्रमणाकान्तं नानाद्रुमलतायुतम् इदं विध्वंसयिष्यामि शुष्कं वनमिवानलः अस्मिन् भग्ने तथा कोपं करिष्यति स रावणः ततो महत्सात्वमहारतद्विपं बलं समानेष्यति राक्षसाधिपः त्रिशूलकालाय स्फटिकायुधं ततो महद्युद्धमिदं भविष्यति अहं च तैः सञ्जति चण्डविक्रमैः समेत्य रक्षोभिरभङ्गविक्रमः निहत्य तद् रावणचोदितं बलं सुखं गमिष्यामि हरीश्वरालयं ततो मारुतवत् क्रुद्धो
मारुतिर्भीम विक्रमः ऊरु वेगेन महता ध्रुवान् क्षेप्तुमखारव ततस्तदनुमान् वीरो बभञ्ज तमदावनं मत्तद्विज समाघुष्टं नानाधूम्लतायुतं तद्वनं मतिर्वृक्षैर्भिन्नैश्च सलिलाशये चूर्णिते पर्वताग्रे च बहुवा प्रियदर्शनं नानाशकुन्तविरुते प्रभिन्नसलिलाशये ताम्रे किशलये क्लान्ते क्लान्तद्रुमलतायुते न बभो तद्वनं तत्र दावानलहतं यथा व्याकुलावरणारेजुर्विह्वला युता लता लतागृहे चित्रगृहेश्च सादिते व्यालैर्मृगैरार्तरवैश्च पक्षिभिः शिलागृहे ऋणमथितैस्तथा गृहे प्रणष्टरूपं तदभुन्महद्वनं सा विह्वला शोकलता प्रताना वनस्थली शोकलता प्रताना जाता दशाश्च प्रमदावनस्य कपिर्बलाधिः प्रमदावनस्य ततः स कृत्वा जगति पतिर्महान् महद्व्यलीकं मनसो महात्मना युत्सुरेको बहुभिर्महाबले श्रिया ज्वलंस्तोरणमाश्रितः कपि इत्यार्षे श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुन्दरकाण्डे 40 सर्गं श्री सीतारामचन्द्रार्पणम् अस्तु। अथ 240 सर्ग तथा पक्षिणादेन वृक्षभङ्गस्वनेन च बभूवुस्त्रास सम्भ्रान्ता सर्वे लङ्कानिवासिनः विद्रुताश्च भयत्रस्ता विनेदुर्मृगपक्षिणा रक्षसां च निमित्तानि क्रूराणि प्रतिपेदिरे ततो गतायां निद्रायां राक्षस्यो विगताननः तद्वनं ददृशुर्भग्नं तं च वीरं महाकपिं स्वता दृष्ट्वा महाबाहुर्महासत्त्वो महाबलः चकार सुमहद्रूपं राक्षसीनां भयावहं ततस्तु गिरिशङ्कासमतिकायं महाबलं राक्षस्यो वानरं दृष्ट्वा प्रपच्छुर्जनकात्मजां कोऽयं कस्य कुतो वायं किं निमित्तमिहागतः कथं तया सहानेन संवादः कृत इत्युत आचक्षुणो विशालाक्षी मा भूते सुभगे भयं संवादमसितापाङ्गी त्वया किं कृतवान् अयम् अथा ब्रवीत् तदा साध्वी सीता सर्वाङ्गशोभना रक्षसां कामरूपाणां विज्ञाने का गतिर्ममा यूयमेवास्य जानीत योऽयं यद्वा करिष्यति अहिरेभ्यः पादान् विजानाति न संशयः अहमप्यतिभीतास्मि नैव जानामि को हेयं वैद्मि राक्षसमैवेनं कामरूपिणमागतं वैदेह्यावत्रं श्रुत्वा राक्षसो विधृताधृतं स्थितः काचित् गतः काचित् रावणाय निवेदितुं रावणस्य समीपे तु राक्षसो विकृतानना विरूपं वानरं भीमं रावणाय न्यवेदिषो अशोकवनिका मध्ये राजन् भीम वपुः कपि सीतया कृतसंवादस्तिष्ठत्यमितविक्रमः न च तं जानकी सीता हरिं हरिणलोचना अस्माभिर्बहुधा पृष्ठा निवेदयितुमिच्छति वासवस्य भवेत् दूतो वै श्रवणस्य वा प्रेषितो वापि रामेण सीतान्वेषणकाङ्क्षया तेनैवाद्भुतरूपेण यत्तत्तं मनोहरं नानामृगगणाकीर्णं प्रमिष्टं प्रमदावनं न तत्र कश्चिदुद्देशो ग्रस्तेन न विनाशिता यत्र सा जानकी देवी स तेन न विनाशिता जानकी रक्षणार्थं वा श्रमाद् वा नोपलक्ष्यते अथवा कः श्रमस्तस्य सैव तेनाभिरक्षिता चारुपल्लवपत्राढ्यं जं सीता स्वयमास्थिता प्रवृद्धा शिंसपावृक्ष स च तेनाभिरक्षिता तस्योग्ररूपस्योग्रं त्वं दण्डमाज्ञातुमर्हसि सीता सम्भाषिता येन वनं तेन विनाशितं मनः परिगृहीतां तां तव रक्षो गणेश्वरः क सीतामभिभाषित जो न स्यात्यक्तजीविता राक्षसीनां वचः श्रुत्वा रावणो राक्षसेश्वरः चिताग्निरिवज्ज्वाला कोपसंवर्तिते क्षणः तस्य क्रुद्धस्य नेत्राभ्यां प्रापतन्नश्रुबिन्दवः दीप्ताभ्यां दीपाभ्यां सार्चिसः स्नेहबिन्दवः आत्मनः सदृशान् वीरान् किङ्करान् नाम राक्षसान् व्याधिदेश महातेजा निग्रहार्थं हनुमता तेषामसिति साहस्रं किङ्कराणां तरस्विनां निर्ययुर्भवना तस्मात् कूटमुद्गरपाणया महोदरा महादंश्रा घोररूपा महाबला युद्धा विमंसा सर्वे हनुमद्ग्रहणोन्मुखा ते कपिं तं समासाद्य तोरणस्थमवस्थितम् अभिपेतुर्महावेगा पतङ्गा इव पावकं ते गदाभिर्विचित्राभिः परिगै काञ्चनाङ्गदै आजग्मुर्वानरश्रेष्ठं शरीरादित्यसन्निभे मुद्गरैः पत्रिशैः शूलैः प्रासतोमर्पाणया परिवार्य हनुमन्तं सहसा तस्थुरग्दतः हनुमानपि तेजस्वी श्रीमान् पर्वतसन्निभ छितावा विद्यलाङ्गूलं ननाद च महाध्वनिं स भूत्वा तु महाकायो हनुमान् मारुतात्मजा पुच्छमास्फोटयामाश लङ्कां शब्देन पूरयन् तस्या स्फुटितशब्देन महता चानुनादिना हेतुर्विहङ्गा गगनादुच्चैश्चेदमघोषयत् जयत्यति बलो रामो लक्ष्मणश्च महाबलः राजाध्यति सुग्रीवो राघवेनाभिपालितः दासोऽहं कौशलेन्द्रस्य रामस्य कृष्णकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजा न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिश्च प्रहर्ता पादपैश्च सहस्रशः अर्दयित्वा पुरीं लङ्काम् अभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि निस्तां सर्वरक्षसां तस्य सन्नाथ शब्देन ते भवन् भयशङ्किता ददृशुश्च हनुमन्तं सन्ध्यां मेघमिवोन्नतं स्वामी सन्देश निःशङ्का सतस्ते राक्षसाः कपिं चित्रे प्रहरणे भीमैरभिपेतुस्ततस्ततः स्वते परिवृतः सूरैः सर्वतः स महाबलः आससादायशं भीमं परिघं तोरणाश्रितं स तं परिघमादाय जघानरजनीचरान् सपन्नगमिवादाय स्फुरन्तं विनतासुतः विचचाराम्बरे वीरा परिगृह्य च मारुति सूदयामास वज्रेण दैत्यानि विशास्त्रदृक् स हत्वा राक्षसान् वीरा किङ्करान् मारुतात्मजा युद्धाकाङ्क्षी महावीरस्तोरणं समवस्थिता ततस्तस्मात् भयान्मुक्ता कतिचित् तत्र राक्षसा नियतान् किङ्करान् सर्वान् रावणाय निवेदयन्
सराक्षसानं नीतं महाबलं निशम्य राजा परिवृत्तलोचना समाधिदेशा प्रतिमं पराक्रमे स्पृहस्तपुत्रं समरे सुदुर्जयं मिथ्यार्ष श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे 244 सर्गा। ओम श्री सीतारामचंद्रार्पणमस्तु। ओम सचित ओम श्री सीतारामचंद्रार्पणमस्तु। अत्र 44 सर्गः। ततः स किंकरान् हत्वा हनुमान् ध्यानमास्थितः वनं भग्नं मया चेत्य प्रासादो न विनाशितः तस्मात् प्रासादमवैद्यमिमं विध्वंसयाम्यहम् इति संचिन्त्य हनुमान् मनसा दर्शयन् बलं चैत्य प्रासादमुत्प्लुत्य मेरुशृंग विवोन्नतम् आरूढो हरिश्रेष्ठो हनुमान् मारुतात्मजा आरुह्य गिरिशङ्कासं प्रासादं हरियूथपा बभूष सुमहातेजा प्रतिसूर्यबोधितः सम्प्रदृश्यतोद्धर्कश्चैत्य प्रासादमुन्नतं हनुमान् प्रज्वलन् लक्ष्म्या परियात्रोपमोऽभवत् स भूत्वा सुमहाकाय प्रभावान् मारुतात्मज धृष्टं मास्फोटयामाशालङ्कां शब्देन पूरयन् तस्या स्फोटिशब्देन महता श्रोत्र घातिना पेतुर्विहङ्गमास्तत्र चित्यपालाश्च मोहिता अस्त्रविजयतां रामो लक्ष्मणश्च महाबलः राजाद्यति सुग्रीवो राघवेनाविपालितः दासोऽहं कौशलेन्द्रस्य रामस्य कृष्णकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मज न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिश्च प्रहर्तापात्पैश्च सहस्रशः धर्षयित्वा पुरीं लङ्कामभिवाद्य च मैथिलीं समृद्धार्थो गमिष्यामि मिष्टां सर्वरक्षसां एव मुक्त्वा महाकायस् चैत्यस्थो हरियूथपदनात् भीम निर्हृदो रक्षसां जनयन् भयं तेन नादेन महता चैत्यपाला शतं ययुः गृहीत्वा विविधानस्त्रान् प्रासान् खड्गान् परश्वदान् विसृजन्तो महाकाया मारुतिं पर्यवार्यन्ते गदाभिर्विचित्राभिः परिगे काञ्चनाङ्गदे आजङ्गुडवानरश्रेष्ठं बाणश्चादिति सन्निभे आवर्तैव गङ्गायास्तु यस्य विपुलो महान् परिक्षिप्य हरिश्रेष्ठं स बभो रक्षसां गणः ततो वातात्मजः क्रुद्धो भीमरूपं समास्थितः प्रासादस्य महांस्तस्य स्तम्भं हेम परिष्कृतम् उत्पाटयित्वा वेगेन हनुमान् मारुतात्मजः ततस्तं भ्रामयामास शतधारं महाबलः तत्र चाग्निः समभवत् प्रासादश्चाप्यदह्यत दह्यमानं ततो दृष्ट्वा प्रासादं हरियूथपः स्वराक्षस हत्वा भद्रेणेन्द्रिवासुरान् अन्तरिक्षस्थितः श्रीमान् इदं वचनमब्रवीत् मादृशानां सहस्राणि विसृष्टानि महात्मनां बलीनां भानडेन्द्राणां सुग्रीववशवर्तिनाम् अटन्ति वसुधां कृष्णां भयमन्ये च वानरा दशनागबलाः केचित् 10 गुणोत्तरा केचित् नागसहस्रस्य बहुवस्तुल्यविक्रमा सन्ति चौगबलाः केचित् सन्ति वायुबलोपमा अप्रमेयबलाः केचित् तत्रासन् हरियूथपा ये दृग्विधैस्तु हरिभिर्भृतो दन्तनखायुधैः शतैः च कोटिभिश्चायुधैरपि आगमिष्यति सुग्रीवः सर्वेषां वो निषूदन नेयमस्ति पुरीलङ्का न यूयं न च रावणः जस्य तिक्ष्वाकुवीरेण बद्धं वैरं महात्मना इत्यादि श्रीमद् रामायणे वाल्मीकि आदि काव्ये सुंदरकांडे 44 सर्गा। ओम श्री सीतारामचंद्रार्पणम् अस्तु। ओम जदक्षरपदभ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसिद्ध पुरुषोत्तम। श्री सीतारामचंद्रार्पणम् अस्तु। जय हनुमान जी, जय हनुमान। संकट मोचन।